नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। यस्य निश्वसितं वेदाः युक्तेदे ब्रोकिलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थमहेश्वरम्। सद्गुरूणां रामकृष्णपरमहंसानाम् अनुग्रहेण आयोजितायां व्याख्यानमालायाम् अध्ययनविधेः अर्थज्ञानपर्यन्तता वा उत अक्षरग्रहणपर्यन्तं प्रवृत्तिः इति विचारे स्मः। तत्र आदौ अध्ययनविधेः अर्थज्ञानपर्यन्तत्वात् पूर्वपक्षः दृष्टः। तदनु सिद्धान्तग्रन्थः आरब्धः। प्राप्तेस्तु गवादिवत् पुमर्थत्वात् विधिस्तदन्तः। यद्यपि अक्षरप्राप्तिरेव फलम् अध्ययनस्य, तर्हि अक्षरप्राप्त्यर्थं कः प्रवर्तते ईदृशं फलम् उद्दिश्य चेत् यथा लोके क्षीररूपफलहेतुभूताः गावः अपि प्रार्थ्यन्ते, तद्वत् वेदार्थबोधः इति फलं मुख्यं। तादृशमुख्यं फलं प्रति हेतुभूताया अक्षरप्राप्तिः सापि फलत्वेन अत्र अर्थ्यते जनैः इति हेतोः प्राप्त्यर्थत्वम् अक्षरप्राप्तिपर्यन्तम् अध्ययनम् इति सिद्ध्यति। फलं नाम तद् वक्तव्यं यन्मुख्यं तद्व्याख्याने एव अवगम्यते। अर्थबोधः एव मुख्यं फलम् इति चेत् तस्यैव फलत्वम् अनुमीयं खलु। किमर्थम् अक्षरप्राप्तिः वर्ण्यते इति चेत् तत्र सूत्रे एव उक्तं यदि मुख्यफलपर्यन्तं विधेयप्रवृत्तिः इति चेत् अर्थज्ञानम् अनुष्ठानार्थम् अनुष्ठानं यत्र सम्भवति बृहस्पतिसवादियागे तद्विषयकस्यैव अध्ययनं स्यात्। तद्विषयकमन्त्राणामेव अध्ययनं स्यात्। यस्मिन् राजसूये ब्राह्मणानाम् अधिकारः नास्ति तादृश राजसूयादिबोधक वेदभागस्य अध्ययनं न स्यात्। अतः फलवद्बोधान्तत्वे अध्ययन अकार्त्स्न्यम् अकृत्स्नम् अध्ययनं प्राप्नोति। अंशतः एव वेदाध्ययनं प्राप्नोति, कृत्स्नस्य भागस्य अध्ययनं न स्यात् इत्याशङ्क्य तर्हि तन्मते कृत्स्नाध्ययनस्य किं फलम् इति चेत् जपः फलं भवति। कृत्स्नप्राप्तिर्जपार्था इत्युक्त्वा लोकवन्नैजो बोधः। यदि उक्तरीत्या अक्षरग्रहणार्थमेव अध्ययनम् इति चेत् अधिकारिनिश्चयः न भवितुमर्हति। अध्ययनविधिः
कीदृशम् अधिकारिणम् उद्दिश्य प्रवृत्तम् इति नैव वक्तुं शक्नुमः। यदि बोधः फलम् अध्ययनविधेः इति चेत् बोधविषये कामना इच्छा यस्य अस्ति बोधकामः अधिकारी इति अधिकारी सुलभः लोकवत् लोके तत्र तत्र अधिकारी कः इति चेत् यत् फलं फलविषये इच्छावान् अधिकारी। अध्ययनविधेरपि अधिकारी कः इति चेत् यः फलज्ञानम् अर्थज्ञानम् इच्छति सः अधिकारी इति वक्तुं शक्यते। अर्थज्ञानपर्यन्तम् अध्ययनस्य प्रवृत्तिः इति चेत् अर्थज्ञानेन अध्ययनस्य परिपूर्णता इति चेत् विपरीतम् अक्षरप्राप्तिपर्यन्तम् इति चेत् अक्षरप्राप्तौ कामोऽपि तस्य न भवति। नाम अर्थं जिज्ञासते बालः इति वक्तुं शक्यते। अथवा वा यः प्रौढो वा यस्य अर्थजिज्ञासा अस्ति सः अध्ययने प्रवर्तते इति वक्तुं शक्यते। किन्तु अधिकारी सुलभः अर्थज्ञानपर्यन्तत्वे अक्षरग्रहणफलत्वे अस्ति अधिकारी न लभ्यते खलु चेत् इयमत्यन्तं दुष्टा। यतः प्रौढस्य कस्यचित् वेदार्थमहिमायाः ज्ञानानन्तरम् अध्ययने यदा प्रवृत्तिः तदानीं जिज्ञासा उपादितुं शक्या। अर्थजिज्ञासया तद्धेतुभूतम् अध्ययनं करोति इति। यदा अष्टवर्ष उपनीतः यः बालः अष्टवर्षः तस्य यदा अध्ययने प्रवृत्तिः तत् किं तस्य जिज्ञासा अस्ति इति वक्तुं शक्यते वा? न भवति। तर्हि कथं पठति? पित्राद्युपदेशात् पठति। बोधस्य विधिफलत्वे बोधकामुद्दिश्य विधातुं शक्यत्वात् सुलभः अधिकारी स्यात् इति चेत् प्राप्तिपक्षेऽपि प्राप्तिकामः उपनीत अष्टवर्षब्राह्मणः अत्र अधिकारी सुलभः एव। किञ्च बोधस्य फलत्वे बोधार्थम् अध्ययनं जिज्ञासा यस्य अस्ति सः अधिकारी इति चेत् तर्हि यस्य तादृशी जिज्ञासा नास्ति सः अधिकारी इत्यतः अध्ययनस्य काम्यत्वापत्तिः। बोधः काम्यः नास्ति, सः अकाम्यः प्राग् बोध्यभानाभावयोः। किञ्च कामनापि भवता कथं वक्तुं शक्या? नाम यस् कस्यचित् वेदार्थे जिज्ञासा जाता इत्यतः अर्थः काम्यसम्पन्नः इत्यतः तस्य अध्ययने प्रवृत्तिः इति चेत् तदपि वक्तुं न शक्यते। प्राग् बोध्यभान अभावयोः। अध्ययनात् प्राक् बोध्यस्य अर्थस्य भाने वा अभाने वा अस्य काम्यत्वं न भवति। दृष्टः अयं हेतुः बोध्यार्थस्य ज्ञाने सति ज्ञाते अर्थे पुनः आकाङ्क्षायाः अनुदयात् जिज्ञासा नास्ति। अस्तु तर्हि अज्ञाते अर्थे भवति खलु चेत् अत्यन्तमज्ञाते अपि अर्थे जिज्ञासा न भवितुमर्हति इत्युक्तं। बोधस्य अग्निहोत्रादिलक्षण वेदार्थस्य अध्ययनात् प्राक् सन्ध्योपासनादिवत् पित्राद्युपदेशतः एव भाने ज्ञाने सति सिद्धत्वादेव सः अर्थबोधः न काम्यः। अभाने तु कामयितुम् अशक्यः। ज्ञाते एव विषये कामना नियमात् इति चेत् न सामान्यतः ज्ञातः अर्थः विशेषार्थज्ञानार्थं प्रवर्तते। तर्हि विशेषार्थ ज्ञानं तस्य काम्यत्वमस्ति, तदर्थम् अध्ययनं तदङ्गतया प्रविष्टम् इति हेतोः अधिकारी लाभोऽपि ज्ञानस्य काम्यत्वमादाय उपादितुं शक्यते इति आक्षिप्ते उच्यते।
ननु सामान्यतः ज्ञाते विशेषतः बुभुत्सा सम्भवति। यद्वा विशेषतः पित्राद्युपदेशाद् अवगते सति औपदेशिकज्ञानस्य प्रामाण्यनिर्णयाय पुनः बोधकामना युक्त इव चेत् तदपि न भवितुमर्हति। उद्देश अयोगात् तर्हि शब्दज्ञानं शब्दप्रयोगः सम्यक् अस्ति। सामान्यतः ज्ञाने सति विशेषज्ञानार्थम् आकाङ्क्षा इति। भेदवादः कियान् अस्ति तत्र च कियान्ति कर्माणि उपदिष्टानि सन्ति तादृश सकलकर्मविषयकं सामान्यज्ञानम् इति नैव सम्भवति। अग्निहोत्रादिविशेषज्ञानानां न तावत् एकबुद्ध्या विशेषाकारेण उद्देशः सम्भवति। बहुविधं ज्ञानमस्ति अत्र, प्रत्येकं भिन्नतां प्राप्तं। बहुविधविशेषज्ञानानाम् एकं सामान्यज्ञानम् इति नैव सम्भवति। नाम यत्किञ्चित् सर्वेषाम् एकं सामान्यं लभ्यते चेत् तादृशं सामान्यं नैव लभ्यते इति हेतोः सर्वविषयकं सामान्यज्ञानम् इति नैव वक्तुं शक्यते। नाम यागः त्रिविधः इष्टिः पशुः सोमः इति त्रिधा विभक्तः इति चेत् त्रयाणामपि सामान्यज्ञानम् इति चेत् तद् अन्यतमविशेषज्ञानं भविष्यति। यतः इष्टिरन्या पशुरन्यः सोमः अन्यः सोमयागः अन्यः इति। सोमे पशुर्भवति पशाविष्टिर्भवति। तर्हि इष्टिं सम्यक् सम्पूर्णतया अज्ञात्वा पशोः सामान्यज्ञानम् अस्ति इति नैव वक्तुं शक्यते। किञ्च पशुं सम्पूर्णतया अज्ञात्वा सोमस्य सामान्यज्ञानम् अस्ति इति नैव वक्तुं शक्यते। अतः एवं भवेत् विशेषज्ञानं तस्मिन् विषये सर्वेषु न भवति चेत् कस्मिंश्चित् विषये विशेषज्ञानं सम्भवति, किन्तु तद् विशेषज्ञानम् अन्यत्र सामान्यज्ञानतां नैव प्राप्नोति। अतः सर्वविषयकसामान्यज्ञानं नैव सम्भवति। अतः सामान्यज्ञानस्य वर्णयितुम् अशक्यत्वात् त्वद्रीत्या सामान्यज्ञानाभावे विशिष्यज्ञानार्थं जिज्ञासायाः उपपादितुम् अशक्यत्वात् अर्थबोधरूपं फलमुद्दिश्य तदङ्गतया अध्ययनं विधीयते इति नैव वक्तुं शक्यते। उद्देश अयोगात् अग्निहोत्रादि विशेषज्ञानानां न तावत् एकबुद्ध्या विशेषाकारेण उद्देशः अनन्ताः क्रियाः कर्मविशेषाः संस्कारविशेषाः अत्र प्रतिपादिताः। तेषां सर्वेषामपि सामान्यज्ञानं मम अस्ति इति नैव वक्तुं शक्यते। विशेषज्ञानम् अस्ति चेत् पुनः अत्र प्रवृत्तिर्न भवत्येव इति दृष्टम्। अतः सामान्यज्ञाने सति विशेषज्ञानार्थम् आकाङ्क्षा अस्ति। अतः अर्थज्ञानस्य काम्यत्वमस्ति, तदङ्गतया अध्ययनं प्राप्तम् इति उक्तं तन्न सम्भवति। अस्तु, सामान्यज्ञानमेव सामान्याकारेण उद्देशे यद्यत् कर्म वेदे विहितं तत्सर्वं मया ज्ञातव्यं, कर्माणि विहितानि इति जानामि इति रीत्या सामान्याकारेण उद्देशः इति चेत् सामान्यमेव विधिफलं स्यात्, न तु ज्ञानविशेषः। विशिष्य तानि तानि कर्माणि ज्ञेयानि इति चेत्
उद्देशोऽपि विशिष्य स्यात् किन्तु विशिष्य उद्देशार्थं सामान्यज्ञानं तत्तद्विषयकतया अपेक्षते तत्तद्विषयकसामान्यज्ञानं सर्वविषयस्य न सम्भवति सर्वविषयकसामान्यज्ञानम् इति चेत् तत्रापि सामान्यतः एव बोधः स्यात् तस्य फलजनकता नास्ति तादृशबोधेन कश्चित् न तृप्यति च सामान्याकारेण सामान्यरूपेण उद्देशे सामान्यमेव विधिफलं स्यात् न तु ज्ञानविशेषः किन्तु तद्रीत्या तु वेष्टव्यं ज्ञानविशेषः एव फलत्वेन वर्णनीयः अतः अर्थजिज्ञासुरधिकारी जिज्ञासोः अंगतया तद्धेतुतया अध्ययनं प्राप्तं काम्यमध्ययनं काम्यः अर्थज्ञानस्य काम्यत्वम् अतः तादृशकामनावान् अधिकारी सुलभो भवति अर्थज्ञानपर्यन्तम् अध्ययनस्य इति दृश्यते तन्न सम्भवति सामान्याकारेण उद्देशे सामान्यवैधुर्यस्य न ज्ञानविशेषः ततः न उद्देशः युक्तः तर्हि अन्ततः किं वक्तुमिष्टं भवता अध्ययनविधेः अक्षरग्रहणमेव फलम् न अर्थबोधः अर्थबोधपर्यन्तं विधेर्व्यापारः नास्ति स्वाध्यायो अध्येतव्यः इति अध्ययनविधिस्तावत् पुरुषम् अध्ययने प्रवर्तयति तच्च अध्ययनम् अक्षरग्रहणात्मकम् इति अस्माकं इति चेत् कारणमस्ति शब्दस्य उच्चारणम् अर्थबोधकामनयैव उच्चार्यते शब्दः तथा च उच्चार्यमाणस्य शब्दस्य अर्थबोध एव नास्ति चेत् बुबोधविषयः कथं भवेत् लोके कश्चित् शब्दं प्रयुङ्क्ते इति चेत् परस्य अर्थबोधो भवतु इत्यर्थम् इदानीं वेदशब्दस्य प्रयोगः भवति अध्ययनकाले भवति किन्तु अर्थबोधकामना नास्ति बुबोधविषयः नास्ति इति चेत् लोकविरुद्धं भाति ननु अर्थावबोधमुद्दिश्य उच्चारण अभावे वेदस्य स्वार्थे तात्पर्यं न स्यात् यतः लोके तथैव अस्ति कश्चन अनर्थकः शब्दः प्रयुज्यते चेत् सः अप्रमाणभूतः इति कथ्यते जवगडदशमुच्चार्य इति उच्यते जवगडदशमुच्चार्य चेत् तत्र जवगडदशसूत्रस्य अर्थमस्ति जवगडदशमुच्चार्य चेत् अस्मात् वाक्यात् कीदृशार्थबोधः भवति अतः अर्थबोधस्तु न भवति इदम् उच्चारणम् अर्थावबोधम् उद्दिश्य न कृतम् इति चेत् तादृश तथा उच्चार्यमाणस्य अर्थस्य प्रामाण्यं न स्यात् तादृशः दोषः इदानीं वेदस्य अपि प्राप्नोति उच्चारणं क्रियते किन्तु अर्थावबोधः न तात्पर्यविषयीभूतः ननु अर्थावबोधम् उद्दिश्य उच्चारण अभावे वेदस्य स्वार्थे तात्पर्यं न स्यात् इत्याशङ्क्य उपक्रमादिलिङ्गगम्यं तात्पर्यं शब्दबलादेव सिद्ध्यति नाम प्रयोक्तुरिच्छा तात्पर्यम् इत्युच्यते प्रयोक्तुः अर्थबोध एव नास्ति चेत् तर्हि तात्पर्यं न स्यात् खलु इति चेत् भो अत्र तात्पर्यं प्रयोक्तुः इति तु नास्ति वेदस्य स्वतः तात्पर्यमस्ति शब्दत्वादेव तात्पर्यमस्ति यत् न तु प्रयोक्तुः लोके तु यः वदति तस्य तात्पर्यम् इत्युच्यते अस्ति चेत् इदानीं तात्पर्यं न घटते तात्पर्यं विनापि प्रयुङ्क्ते इति दोषः स्यात् अत्र तु वक्तुरिच्छायाः तात्पर्यत्वं नास्ति किन्तु शब्दस्य शब्दे एव तात्पर्यमस्ति तत् प्रयोक्तरधीनं न
तात्पर्यं शब्दात् तर्हि अर्थज्ञानम् उद्दिश्य शब्दोच्चारणं लोके व्यर्थं स्यात्। नाम शब्दे एव स्वतः तात्पर्यमस्ति इत्यतः शब्दः तात्पर्यविहीभूतमर्थं बोधयति न तत्र प्रयोक्तुरपेक्षा। तर्हि लोकेपि तथैव भवतु। लोकेपि यथाकथञ्चित् शब्दप्रयोगेपि शब्दस्य यत्र तात्पर्यं तस्य अर्थस्य बोधो भवतु इति चेत् पुरुषसम्बन्धकृतदोषाख्यप्रतिबन्धपरिहारार्थत्वात्। वो सर्वत्र लोकः दृष्टान्तत्वेन स्वीक्रियते, किन्तु किञ्चित् वैलक्षण्यमस्ति। किं वैलक्षण्यम्? वेदाख्यः यः शब्दः तस्य शब्दस्य स्वार्थे तात्पर्यमस्ति। तद् न वेदमन्त्र उच्चारयित्रधीनम्। उच्चारयितुः तात्पर्यं वा नोच्यते तत्र। अतः स्वतस्तात्पर्यविशिष्टस्य शब्दस्य अर्थज्ञानं विनापि उच्चारणं सम्भवति। शब्दे एव तात्पर्यबोधकत्वमस्ति, स्वतः शब्दस्य तादृशं सामर्थ्यमस्ति, तादृशम् अर्थं बोधयति इत्युक्ते बोधः किमुक्तं? तर्हि लोकेपि अर्थज्ञानम् उद्दिश्य शब्दोच्चारणं लोके व्यर्थं। लोके नाम ईदृशः अर्थबोधो भवतु इति शब्दोच्चारणं न यथा शब्दोच्चारणं कर्तव्यं शब्दस्य सामर्थ्यात् तमर्थं गमयति इत्याक्षेपे न तथा अस्ति भो। पुरुषसम्बन्धकृत दोषाख्यप्रतिबन्धपरिहारार्थत्वात् लोके वेदशब्दस्य वेदराशेः स्वतस्तात्पर्यं कथं निर्णीयते? अपौरुषेयत्वात्। अपौरुषेयत्वात् स्वतस्तात्पर्यं तस्य शब्दस्य उच्यते। लौकिकस्य शब्दस्तु अपौरुषेयत्वं नोच्यते खलु, पुरुषेयत्वमेव। तर्हि पुरुषसम्बन्धो जातः इत्यतः यदि लौकिकोऽपि शब्दः तादृशः स्यात्, अपौरुषेयः स्यात्, तर्हि तत्र काचित् गतिः स्यात् तात्पर्यबोधकः। किन्तु अत्र पुरुषसम्बन्धः यः अस्ति स च पुरुषसम्बन्धः दोषजनकः। तादृशदोषजनकस्य पुरुषसम्बन्धरूपः यः प्रतिबन्धकः तत्परिहारार्थं तात्पर्यज्ञानं लौकिकेषु शब्देषु अपेक्षते। पुरुषसम्बन्धकृतदोषाख्यप्रतिबन्धपरिहारार्थत्वात् तात्पर्यज्ञानम् अपेक्षते। लौकिकेषु शब्देषु वेदेषु तथा नास्ति। उद्दिश्य उच्चारणं दोषघ्नं लोके। उच्चार्यमाणस्यापि लौकिकस्यापि शब्दस्य तत्त्वमस्ति। विपरीतं तात्पर्यं बोधयति। तादृशप्रतिबन्धपरिहाराय लोके तु तात्पर्यज्ञाने सति अर्थज्ञानानन्तरमेव अर्थं उद्वा वाक्यरचना इति अर्थज्ञानानन्तरं तादृशशब्दस्य प्रयोगः, अर्थमज्ञात्वा प्रयोगो नास्ति इति स्थाप्यते। वेदे तु तथा नास्ति। यतः वेदे तादृशदोषस्य असत्त्वेन प्रतिबन्धः अपि न भवति। लोके तु शब्दे उच्चारिते तस्य शब्दस्य तदीय सर्वार्थबोधकत्वे सत्यपि पुरुषतात्पर्यवशात् सः शब्दः बोद्धुः अभीष्टः, बोधयितुम् इष्टः यः अर्थः, बोधकस्य यः अभीष्टः तदर्थबोधजनको भवति। तादृशसम्बन्धः एव तत्र प्रतिबन्धकः अस्ति।
सैन्धवमानय इति शब्दोच्चारणे सैन्धवपदस्य उभयत्र शक्तत्वात् उभयार्थबोधने समर्थोऽपि सः शब्दः प्रकरणवशात् तत्र उच्चारणवशाच्च विशेषे अवस्थापकः, अतः तत्र अश्वाद्यानेन न भवति। कुतः अश्वानेन न भवति? अत्र अश्वबोधकत्वं सैन्धवशब्दस्य हीयते वा इति चेत् प्रतिबध्नाति। भोजनप्रकरणे प्रयुक्तः सैन्धवशब्दः पुरुषसम्बन्धात् अनेन पुरुषेण अस्मिन् काले प्रयुक्तः इति हेतोः स च पुरुषः ईदृशार्थबोधनायैव अमुं शब्दं प्रयुङ्क्ते इति तात्पर्यम्। इतरार्थप्रतिबन्धकं सम्पद्यते। वेदे तु तादृशप्रतिबन्धकस्य अभावात् नाम अर्थज्ञानं विनापि उच्चारणं भवति। लोके तु उद्दिश्य अर्थज्ञानं ज्ञात्वैव उच्चारणं कर्तव्यम्। तत् किमर्थम्? उद्दिश्य उच्चारणं दोषघ्नं लोके। वेदे तु उद्देश अयोगात्। उद्दिश्यमानस्य अर्थस्य संपूर्णतः ज्ञानस्य विशेषज्ञानस्य असंभवात् विशेषज्ञानसत्त्वे पुनरध्ययने अप्रवृत्तेः सामान्यतः ज्ञानस्यापि सर्वविषयकस्य असंभवः एव। सामान्यज्ञान असंभवात् विशेषज्ञान असंभवः, सामान्यज्ञानस्यापि अनन्तत्वात् असंभवः। वेदेन प्रतिपाद्यमानानां कर्मणाम् अनन्तत्वात् अनन्त कर्मविषयकसामान्यज्ञानस्यापि असंभवः इति हेतोः तत्र वेदविषये उद्देशं तात्पर्यविषयीभूतमर्थम् अज्ञात्वापि प्रयोगः क्रियते शब्दस्य। लोके तु तथा नास्ति। लोकेऽपि तादृश बोधकसामर्थ्यं शब्दस्य अस्ति, किन्तु व्यवहर्तुः इच्छानुरोधेन तादृशं सामर्थ्यं शब्दे कल्प्यते। क्वचित् एकार्थबोधकत्वं, क्वचित् द्व्यर्थबोधकत्वं, क्वचित् श्रेषः इत्यादि। सर्वत्रापि शब्दः स एव भवति, किन्तु अयमेव अर्थः मया विवक्षितः इति हेतोः तस्यैव अर्थस्य बोधः इष्टः। अन्यार्थं यदि कश्चित् गृह्णाति स उच्यते भवता अन्यथा गृहीतम्। अन्यथा गृहीतत्वं नाम कः अर्थः? तस्य शब्दस्य तु सः अर्थः एव, किन्तु मया सः अर्थः न विवक्षितः, तस्य अर्थस्य ग्रहणे दोषः इति किल आपाद्यते। अतः लोके अर्थस्य उद्दिश्यमानस्य इतरार्थप्रतिबन्धकत्वात् तादृशप्रतिबन्धकपरिहारार्थम् अथवा विपरीतार्थस्य प्रतिबन्धकार्थं ज्ञात्वैव प्रयोगः। तर्हि अर्थज्ञानम् उद्दिश्य शुद्धोच्चारणं लोके व्यर्थं स्यात् चेत् न पुरुषसम्बन्धकृतदोषाख्यप्रतिबन्धपरिहारार्थत्वात् तत्र अर्थज्ञानस्य लोके तु तथा न, वेदे तु तथा नास्ति। अतः वैदिकः शब्दः मन्त्रो वा अर्थज्ञानं विनापि प्रयोक्तुं शक्यः। तादृश उच्चारणहेतुभूताम् अक्षरप्राप्तिमेव बोधयति अध्ययनविधिः। तावता अध्ययनविधेः कृतकारित्वं भवति। अतः अर्थज्ञानपर्यन्तम् अध्ययनविधेः व्यापारः नास्ति। तदर्थत्वे दोषाश्च दृष्टाः एव प्राक्। यद्येवं स्वाध्यायोऽध्येतव्यः इति विधिः अक्षरप्राप्तिमेव बोधयति चेत् तर्हि विचारः कथं स्यात्? वेदेषु यः अर्थः उक्तः तद्विषये ज्ञानमेव सर्वेषां न स्यात्। अभ्यासः, विचारः, प्रयोगः इति विचारः नैव स्यात्, ज्ञानस्यैव असम्भवात् इति चेत् विचारः उत्तरविधिप्रयुक्त उपपद्यते। अध्ययनविधिना अयमर्थः न, अध्ययनविधेः विचारः अर्थः इति न।
न एतावता विचारस्य अत्यन्तम् अनपेक्षितत्वम् उच्यते, किन्तु अन्येन विधिना लभ्यते। विचारः उत्तरविधिप्रयुक्तः ननु अध्ययनविधेः बोधान्तत्व अभावे विचारशास्त्रं न प्रवर्तेत प्रयोजकाभावात्। स्वापि विचारः कर्तव्यः, अर्थः निश्चेतव्यः इति विधिरेव नास्ति खलु। इत्यतः विचारे कस्यापि प्रवृत्तिर्न स्यात् प्रयोजकाभावात् इति चेत् विचार उत्तरविधिप्रयुक्त उपपद्यते। उत्तरविधिः नाम क्रतुविधिः। क्रतुबोधविधयः साङ्गवेदाध्ययनात् आपातप्रतिपन्नाः विरोधपरिहारेण प्रतिष्ठितं निर्णयज्ञानमन्तरेण अनुष्ठापयितुम् अशक्नुवन्तः तन्निर्णयाय क्रतुविचारं प्रयोजयन्ति। ज्योतिष्ठोमेन स्वर्गकामो यजेत इत्यादि क्रतुबोधकाः ये विधयः, तेषां विधीनां सामान्यतः ज्ञानं भवति। सामान्यतः ज्ञानं नाम स्वर्गकामः यः यजमानः सः ज्योतिष्ठोमेन यजेत इति चेदपि ज्योतिष्ठोमः कथं कर्तव्यः इति ज्ञानं विरोधपरिहारेण प्रतिष्ठितं नाम तत्र तत्र अंगोपदेशे अस्ति, कस्य अंगस्य अत्र आनयनं, कस्य अंगस्य अभावः इति विचारे कृते प्रतिष्ठितं निर्णयज्ञानं, निश्चयात्मकं ज्ञानं भवति। ईदृशं निश्चयात्मकं ज्ञानं विना अनुष्ठानं न भवति। यतोहि विधिना निश्चयात्मके ज्ञाने सत्येव तदनन्तरं प्रवृत्तिः, अन्यथा संशये सति कर्मणः मध्ये कर्मणः समाप्तिरेव न स्यात् इति हेतोः निश्चितार्थे ज्ञाते तदनन्तरं प्रवृत्तिः। तथा च क्रतुबोधविषयः साङ्गवेदाध्ययनात्, यथा कथञ्चित् जनाः अंगैः सह पठित अंगैः सह अध्ययनात् अनन्तरमपि आपाततः प्रतिपन्नाः। यथा सत्त्वञ्जुहोति इत्यादि वाक्यं दृष्टं, तत्र सत्त्वञ्जुहोति इत्यत्र सप्तमः कर्मत्वेन विधीयन्ते होमे इति चेदपि तत्र अग्रे विनियोग आदर्शनात् करणत्वेन परिणामः कृतः इति चेत् तत्र सत्त्वञ्जुहोति इति इत्यस्य शत्रूणां कर्मत्वमस्ति इति यज्ञानं तद् आपादतः। अग्रे विनियोग आदर्शनात् करणत्वेन परिणामः क्रियते, अतः सत्तुभिः सत्तूनां करणत्वेन अन्वयः इति निश्चयात्मकम् इति ईदृश विरोधपरिहार अकरणे सति संशयः एव स्यात्। तर्हि किमर्थं सत्तूनां कर्मत्वं किं कुतो उक्तं, कुतः उक्तम् इत्यादि संशयः स्यात्। अतः आपादप्रतिपन्नाः अपि विरोधपरिहारेण प्रतिष्ठितं निश्चितं निर्णयज्ञानम् अन्तरेण अनुष्ठापयितुम् अशक्नुवन्तः, अनुष्ठाने पुरुषं प्रेरयितुम् अशक्नुवन्तः तन्निर्णयाय अनुष्ठानबोधक अर्थनिर्णयाय कर्तुविचारं प्रयोजयन्ति। कर्तुविचारो नाम क्रतुबोधकविधेः तदङ्गबोधकविधीनाञ्च अर्थविचारः। अतः कर्मबोधकानां विधीनामपि अनुष्ठानार्थम् अर्थज्ञानस्य अपेक्षिततया अर्थज्ञानस्य अनुष्ठानाङ्गत्वेन कर्तुविधीनाम् अर्थप्रयोजकत्वं, विचारप्रयोजकत्वं न तु अध्ययनविधेः। विचार उत्तरविधिप्रयुक्तः भूते क्रतुबोधविषयः ये विधयः ते विचारम् आक्षिपन्ति, तत्र प्रयोजयन्ति। श्रवणविधिस्तु साक्षादेव ब्रह्मविचारं विधत्ते।
श्रोतव्य श्रुतिवाक्येभ्यः आत्मावरे द्रष्टव्य श्रोतव्यो मंतव्यो निध्यासितव्यः इत्यादि यानि ब्रह्मपराणि वाक्यानि तेषां कथं बोधप्रयोजकत्वम् इति चेत् कर्मकाण्डगतानां तु एवं रीत्या क्रियाकलापज्ञानार्थं विचारस्य अपेक्षा ततः विचाराक्षेपकत्वं तेषां तर्हि ब्रह्मकाण्डगतानां मन्त्राणां कथम् इति चेत् श्रवणविधिस्तु साक्षादेव ब्रह्मविचारं विद्यते ब्रह्मबोधकाः ये मन्त्राः तेषां मन्त्राणां किं फलं ब्रह्मस्वरूपप्रतिपादनमेव फलं तर्हि ब्रह्मविचारं स्वतः एव ते बोधयन्ति नाम ते मन्त्राः तेषां ते मन्त्राः किमर्थं ब्रह्मबोधनाय प्रवृत्ताः ब्रह्मबोधनं च अर्थज्ञानं विना कथं भवति अतः अर्थज्ञानम् उपेक्षते इति श्रवणविधिस्तु साक्षादेव ब्रह्मविचारं विद्यते कर्तुविधीनां साक्षात् कर्तुविधायकत्वं कर्त्वङ्गतया क्रतोः परिज्ञानार्थं विचारापेक्षा इति ब्रह्मबोधकविधीनां तु स्वप्रतिपाद्यमान ब्रह्मणः ज्ञानार्थं साक्षादेव अर्थबोधकत्वम् अर्थापेक्षा अस्ति तत्र एवं सति श्रवणविधेः स्वविधेयप्रयोजकत्वं स्वं विधिः स्वविधेयं ब्रह्म तादृश ब्रह्म प्रयोजकत्वं क्रतुविधीनां च स्वविधेय उपकारी प्रयोजकत्वम् इत्युपपद्यते स्वविधेयः यः अर्थः तत्प्रयोजकः तत्प्रयोजकः अर्थः इत्यतः अर्थापेक्षा अस्ति क्रतुविधीनां तु स्वविधेय उपकारी प्रयोजकत्वं स्वपदेन विधिः स्वविधेयः क्रतुः कृतुपकारी अनुष्ठान प्रयोजकत्वम् अर्थज्ञानस्य इति उपपद्यते तराम् अतः अध्ययन विधेः अर्थज्ञानं लभ्यते इति न उत्तरविधेः क्रतुबोधकविधिभिः विचारः आक्षिप्यते तत्र अपेक्षितत्वात् तत्स्वरूपज्ञानार्थम् अर्थस्य अपेक्षितत्वात् विचारः आक्षिप्यते ब्रह्मबोधकविधीनामपि ब्रह्मार्थज्ञानार्थं मन्त्रार्थज्ञानम् अपेक्षते कथंचित् अर्थबोधः भवताभिः स्वीक्रियते इति चेत् किमर्थं क्रतुविधेः अङ्गतया उच्यते अत्रैव वदामः नाम किं क्रतुविधिविवक्षेऽपि साक्षात् विधेयस्तु क्रतुरेव क्रतोः परिज्ञानार्थम् अर्थज्ञानम् अपेक्षते इति यथा उच्यते तद्वत् अत्रापि साक्षात् अर्थज्ञानमेव विधेयम् अध्ययन विधेयरपि तदपेक्षिततया अक्षरप्राप्तिर्विधीयते इत्येव वक्तुं शक्यते खलु लघुभूतं स्यात् इति चेत् वेदमन्त्राः द्विविधाः कर्मकाण्डगताः ब्रह्मकाण्डगताः इति अध्येतव्यः इति अध्ययनविधेः एव सर्वत्र नाम अर्थज्ञानपर्यन्तं प्रयोजकत्व अङ्गीकारे कश्चन क्लेशः अस्ति कः क्लेशः इति चेत् अध्ययनं सर्वेषां नित्यं त्रैवर्णिकानां ब्राह्मणानां क्षत्रियाणां वैश्यानां च विचारोऽपि तादृशो भवतु क्लेशो नास्ति यतोहि यागादिषु अधिकारः अपि त्रैवर्णिकानाम् अस्ति क्षत्रियस्यापि कश्चन यागः अस्ति वैश्यस्यापि इति हेतोः अर्थज्ञानस्य फलत्वेन विद्यमानं यद् अनुष्ठानं तत् त्रैवर्णिकानाम् अस्ति अतः तदपेक्षितम् अध्ययनं त्रैवर्णिकानाम् इति तत्र क्लेशो नास्ति किन्तु ब्रह्मकाण्डगतमन्त्राणाम्
अधिकारी कः ब्रह्मविचारः कः ब्रह्मविचारः केन कर्तव्यः इति चेत् स ब्रह्मविचारः सर्वस्य न विहितः परमहंसस्यैव ब्रह्मविचारः स एव तत्र अधिकारी भवति इत्यस्ति किन्तु इदानीम् अध्ययनविधेः अर्थज्ञानपर्यन्तत्वे अध्येयस्य वेदस्य एकतरमन्त्राः ये सन्ति ब्रह्मबोधकाः तेषामपि ज्ञानं साध्यं तत्र ब्रह्मबोधकमन्त्राणां ये अर्थाः ब्रह्मप्रतिपादकाः ब्रह्मरूपः अर्थः तादृश अर्थज्ञाने जिज्ञासा नास्ति चेदपि अध्ययनविधौ अधिकारित्वेन निर्दिष्टः इति हेतोः तस्यापि ब्रह्मविचारापत्तिः सर्वस्यापि जातिभेदेन न यः परमहंसो नास्ति तस्यापि ब्रह्मविचारे अधिकारापत्तिः तन्नेष्यते तदुच्यते अध्ययनविधिप्रयुक्तिपक्षे तु अर्थविचारस्य अध्ययनविधिप्रयुक्तिपक्षत्वं यथा क्रतुविधिना विचारः प्रयुज्यते इतिवत् अध्ययनविधिना प्रयुज्यते इत्यपि वक्तुं शक्यते खलु अध्ययनविधिना विचारः प्रयुज्यते विचाराङ्गतया अक्षरग्रहणं क्रियते इति चेत् यद्येवम् अङ्गीक्रियेत अध्ययनविधिप्रयुक्तिपक्षे तु तद्विधेः क्रतुद्वारा स्वर्गसिद्धिपर्यन्तत्वात् अध्ययनविधेः क्रतुद्वारा स्वर्गसिद्धिपर्यन्तत्वात् क्रत्वनुष्ठानस्यापि तत्प्रयुक्तत्वम् अध्ययनविधिप्रयुक्तत्वात् क्रतुविधि वैयर्थ्यमापद्यते इति प्रथमः दोषः यथा अक्षरग्रहणमेव फलम् इति नोच्यते विचारः फलं विचाराङ्गतया अध्ययनं कर्तव्यत्वेन उपदिश्यते इति एवमेव अध्ययनविधेः विचारः फलम् इति चेत् विचारस्य अनुष्ठानार्थत्वात् विचाराङ्गभूतम् अनुष्ठानमपि अध्ययनविधिनैव उच्येत इति हेतोः पुनः अनुष्ठानबोधकक्रतुविधीनां वैयथ्यम् अध्ययनविधिप्रीतिपक्षे तु तद्विधेः क्रतुद्वारा स्वर्गसिद्धिपर्यन्तत्वात् अध्ययनविधेः क्रतुद्वारा स्वर्गसिद्धिपर्यन्तत्वात् तदङ्गभूतस्य विचाराङ्गभूतक्रत्वनुष्ठानस्यापि तत्प्रयुक्तौ अध्ययनविधिप्रयुक्तौ क्रतुविधिवैयर्थ्यमापद्येत क्रतुविधेः स्वतः व्यर्थता एव स्यात् क्रतुविधिवैयर्थ्यमापद्येत इति एकं ननु अध्ययनविधेः त्रैवर्णिकमात्रं प्रति नित्यत्वात् त्रैवर्णिकानाम् अध्ययनविधेः नित्यत्वात् विचारस्यापि तत्प्रयुक्तौ विचारस्यापि तल्लभ्येत यथा अध्ययनस्य नित्यत्वं तद्विचारस्यापि त्रैवर्णिकानां प्रति नित्यत्वं लभ्येत अन्यथा नास्ति क्रतुविचारस्य नित्यत्वम् अध्ययनविधिप्रयुक्तत्वे सति लभ्यते नाम यदि अध्ययनविधिनैव विचारः इति चेत् अध्ययनविधेर्नित्यत्वादेव विचारस्यापि नित्यत्वं तदङ्गभूत अनुष्ठानस्यापि नित्यत्वं लभ्यते विचारस्यापि तल्लभ्येत नित्यत्वं लभ्येत अन्यथा अध्ययनविधिप्रयुक्तत्व अभावे नित्यत्वं न लभ्येत इति चेत् तथा नास्ति क्रतुविचारस्यापि त्रैवर्णिकत्वम् इष्यते क्रतुविचारस्यापि त्रैवर्णिकमात्रेपि नित्यत्वसिद्धिः न अध्ययनविधिना अक्षरप्राप्तिपर्यन्तं
अध्ययनविधेः नित्यत्वं न केवलम् अध्ययनं नित्यम् इति बोधयति किन्तु विचारोऽपि नित्यः इति बोधयति। अतः विचारस्यापि अध्ययनमिति प्रयुक्तत्वं तत्र विचारस्य काम्यत्वम् अध्ययनस्य नित्यत्वम् इति न, अध्ययनस्यापि नित्यत्वं विचारस्यापि नित्यत्वम् इति स्वीक्रियते इति उक्ते। तर्हि यथा अध्ययनस्यापि नित्यत्वं विचारस्यापि नित्यत्वं तत्र विचारः कीदृशः? किं वा ब्रह्मविचारस्य यथा क्रतुविचारस्य नित्यत्वं तदध्ययनस्य नित्यत्वम् उच्यते एवं ब्रह्मविचारस्यापि नित्यत्वम् अभिमतं वा इति चेत् तत्र आद्यः अस्मन्मतेऽपि समः। क्रतुविचारस्य नित्यत्वं त्रैवर्णिकानामपि तत्र अधिकारः अध्ययनम् इति अस्माभिः दृश्यते, किन्तु ब्रह्मविचारस्य तथा नास्ति। अतो नित्यः त्रैवर्णिकमात्रस्य नित्यः क्रतुविचारः। किमर्थं? यतः अकरणे प्रत्यवायश्रवणात् क्रतवः त्रैवर्णिकानां नित्याः, त्रैवर्णिकानामपि अकरणे प्रत्यवायश्रवणात् क्रतुविचारः त्रैवर्णिकानामपि नित्यः। किन्तु ब्रह्मविचारः न नित्यः, द्वितीयः अनिष्टः। आद्यः नाम क्रतुविचारस्य त्रैवर्णिकमात्रेऽपि नित्यत्वसिद्धिः इत्यर्थः अस्मदभीष्टः, किन्तु ब्रह्मविचारस्य तु तात्त्वं न स्वीक्रियते। द्वितीयः अनिष्टः इत्याह ब्रह्मविचारः पुनः परमहंसस्यैव नित्यः इति अनुषङ्गः। ब्रह्मविचारः पुनः परमहंसस्यैव। इदानीं चिन्तयतु, यदि अध्ययनविधेः अर्थज्ञानपर्यन्तत्वे यथा अध्ययनं त्रैवर्णिकानां नित्यं तच्च अध्ययनं वेदस्य भवति इति चेत् मंत्रब्राह्मणात्मकस्य द्विविधस्य वेदस्य अध्ययने अर्थविचारे यथा त्रैवर्णिकानाम् अधिकारः सर्वेषाम् एवं कर्मकाण्डे कर्मकाण्डगतमन्त्राणाम् अध्ययने ज्ञाने च यथा त्रैवर्णिकानाम् अधिकारः एवं ब्रह्मकाण्डगतमन्त्राणां तदर्थज्ञाने च त्रैवर्णिकानां नित्यः अधिकारः स्यात्, किन्तु तन्नेष्यते। परमहंसस्यैव ब्रह्मविचारे नित्यः अधिकारः नित्यः, अन्यस्य तु सः इच्छया कर्तुं शक्नोति, तेन न कर्तव्यमिति तु नास्ति, किन्तु ब्रह्मविचारः नित्यतया कर्तव्यः चेत् तु परमहंसस्य। इदं वैलक्षण्यं कथम् उपपादितुं शक्यते इति अध्ययनविधेः अर्थज्ञानपर्यन्तत्वे। यदि अक्षरप्राप्त्यर्थम् अध्ययनम् इत्युच्यते, सर्वैरपि अक्षरग्रहणं कर्तव्यमेव अस्ति, ब्रह्मबोधकमन्त्राणां वा भवतु कर्मकाण्डगतानां मन्त्राणां वा भवतु। अधीतानां मन्त्राणां यस्मिन् अर्थे प्रवृत्तिः तदनुरोधेन, नाम कर्तुबोधकमन्त्राणाम् अनुष्ठापकानां कर्तुविधीनां प्रवृत्तिः यमुद्दिश्य यस्य कर्तुम् इच्छा भवति, अधिकारी भवति, योग्यः भवति, तस्मिन् प्रवृत्तिः तस्य प्रवृत्त्यर्थं सः तादृशमन्त्रार्थं ज्ञानं मन्त्रार्थं जिज्ञासते, ततः पठति, अवगच्छति, प्रवर्तते। यस्तु विरक्तः ब्रह्मपदार्थं जिज्ञासते, सः व्रतादीना वानप्रस्थाद्य आश्रमानुष्ठानेन परमहंसो भूत्वा तदनन्तरं ब्रह्मपदार्थं ज्ञातुं शक्नोति। यस्तु तादृशः तेन अवश्यं ब्रह्मविचारः कर्तव्यः, तस्यैव सः नित्यः, गृहस्थस्य अवश्यं कर्तव्यः इति नास्ति। ईदृशः अर्थभेदः अध्ययनविधेः अक्षरग्रहणपर्यन्तत्वे सति सङ्गच्छते। अधिकारिभेदः अध्ययनविधेः एव अर्थज्ञानपर्यन्तत्वे सति सर्वेषां यथा अध्ययनं नित्यं तद्वत् तदर्थभूतविचारः
द्विविधः ब्रह्मविचारोऽपि नित्यतया सर्वेषां प्राप्नोति तन्नेष्टम् ब्रह्मविचारः पुनः परमहंसस्यैव इति उक्तम् किन्तु तत् सार्वत्रिकं सार्वजनिकं स्यात् दैवनिकं स्यात् अध्ययनविधेः अर्थज्ञानपर्यन्तत्वे अतः अध्ययनविधेः अक्षरग्रहणान्तत्वम् एष्टव्यम् पुनरपि पृच्छति इतः प्राग् उक्तं तर्हि अर्थज्ञाने कस्यापि प्रवृत्तिर्न स्यात् इति चेत् तत्र अर्थज्ञाने प्रवृत्तिः येषाम् अस्ति येषाम् इच्छा अस्ति नाम क्रतुविधीनाम् अर्थज्ञानेनैव प्रवर्तकत्वम् इत्यतः अर्थज्ञाने प्रवृत्तिर्भवति इत्युक्तम् किञ्च यस्तु तत्रापि यस्य तु तत्रापि इच्छा नास्ति सः अर्थं नैव पठेत् खलु चेत् तद्विषये निन्दापि अस्ति भोः अतः अन्यः विधिः अस्ति अर्थज्ञानार्थं तेन अर्थज्ञानं लभ्यते ननु उक्तरीत्या अध्ययनस्य अक्षरग्रहणान्तत्वे अर्थज्ञानम् अविहितं स्यात् अर्थज्ञानस्य विधानमेव न स्यात् स्वाध्यायोऽध्येतव्यः इति विधिः अध्ययनमेव बोधयति अर्थज्ञानं न बोधयति इत्यतः अर्थज्ञाने प्रवृत्तिर्न स्यात् चेन्नैवं वाक्यान्तरेण तद्विधानात् किं वाक्यं ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदो ध्येयो ज्ञेयश्चैति तद्विधिः तत्र निष्कारणशब्देन अध्ययनज्ञानयोः काम्यत्वं निवार्यते इदं फलम् उद्दिश्य इति नास्ति निष्कारणः कारणस्य अभावः कारणाभावः नाम इदं फलं जनयति वेदः तदर्थश्च अतः अतो हेतोः त्वमधीष्व इत्यादि फलोपन्यासः नापेक्षितः फलोपन्यासं विना वेदः पठनीयः वेदार्थो ज्ञातव्यः इति धर्मः कर्तव्यत्वेन विहितः इति हेतोः स धर्मः स निष्कारणः इति निष्कारणः इति कथनेन वेदार्थस्य काम्यत्वं प्रतिपादितं मध्ये यस्य कामना अस्ति सः अध्ययनं करिष्यति इति काम्यत्वं नास्ति ब्राह्मणेन निष्कारणो धर्मः षडङ्गो वेदो ध्येयो ज्ञेयश्चेति तद्विधिः तत्र निष्कारणशब्देन अध्ययनज्ञानयोः काम्यत्वं निवार्यते अध्येयो ज्ञेयश्चेति तत्र ज्ञेयपदं च अध्ययनपदस्य अक्षरग्रहणान्तत्वं स्पष्टयति यदि अध्ययनमेव अर्थज्ञानपर्यन्तम् इति स्यात् तर्हि ज्ञेयपदं व्यर्थम् अतः ज्ञेयश्च इति ज्ञानबोधकं नाम वेदार्थज्ञाने प्रवर्तकः विधिः अन्यः अस्ति इति हेतोः अध्ययनविधेः तत्र व्यापारः नापेक्षितः तत्र निष्कारणशब्देन अध्ययनज्ञानयोः काम्यत्वं निवर्तते अर्थज्ञाने पुरुषप्रवृत्तिकरं वचनद्वयं शाखान्तर्गतं निरुक्तकारः यास्कः एवम् उदाजहार अर्थज्ञाने पुरुषस्य प्रवृत्तिः अन्येन वाक्येनापि भवति इति निरुक्तकारः यास्कः एवम् उदाजहार तत्र ज्ञानप्रशंसा अज्ञाननिन्दा च अस्ति स्थाणुरयं भारहारः किलाभूत् अधीत्य वेदं न विजानाति योऽर्थम् योऽर्थज्ञ इत् सकलं भद्रमश्नुते नाकमेति ज्ञानविधूतपाप्मा यथैव हि वेदस्य अध्ययनं नित्यम् अनध्याये पातात् इत्यादिभिः अध्ययन अकरणे अन्येषां निन्दा स्तुता एवमेव अनर्थकाध्ययनस्यापि निन्दा अस्ति स्थाणुरयं भारहारः किलाभूत् स्थाणुशब्देन शाखारहितः फलपुष्पादिरहितः मूलभागः उच्यते तत्र तादृशस्य वृक्षस्य किं फलम् इति चेत्
न पत्रादिकम् उत्पद्यते नैव शाखाः सन्ति तत्र मूलं केवलं भारं वहति एवं यः पुरुषः वेदम् अधीत्य अर्थं न जानाति अधीत्य वेदं न विजानाति योऽर्थं यः वेदमधीत्य अर्थं न विजानाति सः अयं स्थाणुः भारहारः किल अभूत् इति आद्याभ्यां पादाभ्याम् अनर्थज्ञस्य निन्दा केवलं भारं वहति सः वेदः अधीतः इति तेन किं तत् फलं किं तस्य अर्थः कः इति न जानाति केवलं भारहारः स च पुनः धरति तं वेदं धरति तस्य किञ्चित् अन्यत् फलम् अस्ति इति चेदपि यद् अभीष्टं फलं तन्न प्राप्तं पापक्षयनिवृत्तिः इत्यादिकम् अस्ति तावदापि वस्तुतः किमर्थम् अध्ययनं प्रवृत्तम् अर्थज्ञानार्थम् अर्थज्ञानम् अवश्यं सम्पादनीयम् अध्ययनविधेः तावदर्थः नास्ति चेदपि किन्तु अर्थज्ञानम् अवश्यं सम्पादनीयम् तत्र यः न प्रवर्तते सः भारहारः किल अभूत् तर्हि अर्थज्ञस्य यः अर्थज्ञः इति सकलं भद्रमश्नुते इति निश्चयेन सकलं भद्रमश्नुते सर्वविधं सौभाग्यं प्राप्नोति इह नाकमेति ज्ञानविधूतपाप्मा नाकं स्वर्गमेति अमुष्मिन् लोके च सुखी भवति ज्ञानविधूतपाप्मा वेदार्थज्ञानेन विधूतपापः पापानाम् अपनोदनं कृत्वा पापान्यपनुत्य स्वर्गं प्राप्नोति अतः ईदृशाः विधयः सन्ति वेदार्थे प्रवर्तकाः इति हेतोः अध्ययनस्य तत् प्रवर्तकत्वं नास्ति स्थाणुरयं भारहारः किलाभूत् अधीत्य वेदं न विजानाति योऽर्थम् योऽर्थज्ञैः सकलं भद्रमश्नुते नाकवेति ज्ञानविधूतपाप्मा यद् गृहीतम् अविज्ञातं निगदेनैव शब्द्यते अनग्नाविव शुष्कैधो न तज्ज्वलति करिहित् यद् अधीतम् इति पाठभेदः अस्ति उभयत्रापि यद् अधीतं यद् गृहीतं नाम अक्षरानुपूर्वी गृहीता इत्यतः गृहीतम् अधीतम् इति चेत् अधीतम् इत्यस्य अध्ययनस्य स एव अर्थः यद् अधीतम् अविज्ञातम् गृहीतम् अविज्ञातम् इत्यनेन कथं ग्रहणम् अक्षरविषयकं विज्ञानम् अर्थविषयकम् अर्थविषयकज्ञानाभावात् मन्त्रः अविज्ञातः इत्यतः यद् गृहीतम् अविज्ञातं निगदेनैव शब्द्यते अर्थज्ञानं विना व्यक्ततया स्पष्टतया उच्चारणं क्रियते चेदपि भवान् सम्यक् उच्चारणं करोति तस्य फलं नास्ति कुतः एधः काष्ठं शुष्कं भवति चेत् सम्यक् ज्वलति किन्तु शुष्कस्य काष्ठस्य भूमौ स्थापनमात्रेण ज्वलनं न भवति वह्नौ स्थापनं यदि वह्नौ स्थापयेत् तर्हि सम्यक् ज्वलति काष्ठस्य यावत् वा सामर्थ्यं भवतु वह्निस्थापनेनैव दाहजनकत्वं भवति तद्वत् भवता सम्यक् अधीतं चेदपि अर्थज्ञाने सत्येव तस्य साफल्यं ज्ञायते अन्यथा अनग्नाविव शुष्कैधश्चेदपि अनग्नौ यथा न ज्वलति तद्वत् तव वेदोपि अर्थज्ञानं विना अधीतः वेदोपि न ज्वलति अनग्नाविव शुष्कैधो न तज्ज्वलति तर्हि अस्मिन् मन्त्रद्वये योऽर्थज्ञः इति अनेनैव इत्यनेनैव अर्थेन वेदार्थज्ञानं प्रशस्यते योऽर्थज्ञैः सकलं वदनमश्नुते इति अर्थेन वेदार्थज्ञानं प्रशस्यते इतरेण अर्थत्रयेण ज्ञानराहित्यं निन्द्यते अर्थत्रयेण इत्यस्ति इतरार्थेन युक्तः पाठः सः भाति यतोहि योऽर्थज्ञैः सकलं भद्रमश्नुते नाकमेति ज्ञानविधूतपाप्मा इति उत्तर
उत्तरार्धस्य सर्वस्यापि अर्थज्ञानप्रशस्तिबोधकत्वं पूर्वार्धस्य निन्दकत्वम् अस्ति इत्यतः इतरेण अर्थेन ज्ञानराहित्यं निन्द्यते इति समीचीनः पाठः। यः वेदार्थं जानाति सः सोऽयम् इहलोके सकलं श्रेय प्राप्नोति। तादृशः वेदार्थज्ञानवान् सः इहलोके सकलं श्रेयः सकलं भद्रम् अश्नुते प्राप्नोति। तथा तेन ज्ञानेन पापक्षये सति नाकमेति ज्ञानविधूतपाप्मा इति पापक्षये सति मृतः स्वर्गं प्राप्नोति। इहलोके मरणानन्तरं स्वर्गं प्राप्नोति। तदेकं तदेत ऐहिकम् आमुष्मिकं च ज्ञानफलं तैत्तिरीयाः मन्त्रोदाहरणेन तदीय तात्पर्याविधायि ब्राह्मणेन च स्पष्टीचक्रुः इति तैत्तिरीयं ब्राह्मणमस्ति। ये अर्वान् उत्तवा पुराणे इति ये अर्वान् उतवा पुराणे वेदं विद्वागुंसमभितो वदन्त्यादित्यमेव ते परिवदन्ति सर्वे अग्निं द्वितीयं तृतीयं च हंसमिति यावतीर्वै देवतास्ताः सर्वा वेदविधिब्राह्मणे वसन्ति। तस्मात् ब्राह्मणेभ्यो वेदविद्यो दिवे दिवे नमस्कुर्यान्ना श्रीलङ्कीर्तये देता एव देवता प्रीणाति। ये अर्वान् उतवा पुराणे अर्वाञ्चि काले अथवा पुराणे वा काले वेदं विद्वागुंसम् अभितो वदन्ति। वेदशब्देन शब्दाख्यः वेदः वेदं विद्वागुंसम् इति विदज्ञाने इत्यनेन वेदार्थज्ञानिनः उच्यन्ते। वेदं विद्वागुंसम् अभितो वदन्ति। अभिवदनं नाम दूषणम् अन्यथा वदनम्। अभितो वदन्ति ते मन्यन्ते एवम् ईदृशान् ब्राह्मणान् दूषयामः इति, किन्तु तथा नास्ति। आदित्यमेव ते परिवदन्ति। आदौ आदित्यं दूषयन्ति ते, तदनु अग्निं दूषयन्ति, तदनु वायुं दूषयन्ति। सर्वदूषकत्वम् आगच्छति। लोकः अयं त्रिभिर्व्याप्तः आदित्यः अग्निः वायुरिति चेत् सर्वान् दूषयन्ति इत्यागच्छति। आदित्यमेव ते परिवदन्ति सर्वे अग्निं द्वितीयं तृतीयं च हंसं हंसशब्देन वायुमुच्यते इति अत्रैव वेदं विद्वान् इति अर्थाविज्ञः पुरुषः स च द्विविधः। अर्वाचीनकाले समुत्पन्नः चतुर्दशविद्यास्थानकुशलः कश्चित् उपाध्यायः। पुरातनकाले समुत्पन्नः व्यासादिश्च। तदेव ये अर्वान् उत वा पुराणे इति कालिको व्यासो वा अर्वाचीनकाले उत्पन्नः उपाध्यायो वा तमेतम् उभयविधं विद्वांसं विद्यामद धनमद कुलमदोपेताः पंडितं मन्याः आत्मानं पंडितं मन्यन्ते ये पंडितं मन्याः ये पुरुषाः अभितः विद्यादिषु दूषयन्ति। अन्या विद्या न ज्ञाता इति वेदार्थज्ञानिनं यदि दूषयन्ति चेत् ते सर्वे आदित्यमेव प्रथमं सर्वतः दूषयन्ति। आदित्यापेक्षया द्वितीयम् अग्निं दूषयन्ति। तदुभयापेक्षया तृतीयं हंसं दूषयन्ति। हंसो नाम हन्ति सदा गच्छति हंसो वायुः। यतः अयं वेदविद्यः अस्ति सः अग्न्यादिरूपेण अस्ति। अग्न्यादिरूपत्वं च वेदविदः आम्न्यातम् अग्नेर्वायोरादित्यस्य सायुज्यं गच्छति इत्यनेन
तासां देवतानां स्वरूपेण अस्ति अयं वेदवित् अतः तद्दूषकत्वम् आगच्छति अस्य न केवलं त्रयाणां देवतानां तिसॄणां देवतानां दूषकत्वं किन्तु सर्वासां देवतानां यतः यावतीर्वै देवताः ताः सर्वा वेदविधिब्राह्मणे वसन्ति न केवलम् एतद् देवतात्रयं किन्तु सर्वाः अपि देवताः वेदविधि वसन्ति तस्मात् कारणात् ब्राह्मणान् वेदविधिं दृष्ट्वा स्मृत्वा वा प्रतिदिनं नमस्कुर्यात् तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यात् तावन्मात्रं न तेषु दोषाः नैव भवन्ति इति न युगे युगे च ये धर्माः तत्र च ये द्विजाः तेषां निन्दा न कर्तव्या युगरूपा हि ब्राह्मणाः इत्यनेन दोषाः भवन्त्येव कलिदोषः कलेः आक्रमणं तेषु भवत्येव अतः ते दोषं नैव आचरन्ति इति न तस्य दोषस्य प्रचारः त्वया न कर्तव्यः तस्मिन् विद्यमानं न तु तस्मिन् विद्यमानमपि दोषं कीर्तयेत् ते स्तुत्याः ते अत्यन्तं स्तुत्याः एव तत्र संशयः नास्ति यदि तत्र निन्द्यहेतुभूतः कश्चन दोषः स्यादपि तस्य दोषस्य कीर्तनेन तव किञ्चित् फलं न जायते इति हेतोः तत् कीर्तनं त्याज्यं नाश्लीलं कीर्तयेत् इति न तु तस्मिन् विद्यमानं दोषमपि कीर्तयेत् एवं सति तत्तन्मन्त्रार्थभूताः सर्वापि देवताः वेदार्थविदाः स्मर्यमाणतया तदीयहृदये अवस्थिताः अयं नमस्कृता दोषे अतः तस्य मन्त्रस्य मन्त्रार्थतया सर्वाः देवताः ब्राह्मणे वसन्ति इति हेतोः यः ब्राह्मणं नमस्करोति सः ब्राह्मणमेव तोषयति इति न वेदविदं ब्राह्मणं किन्तु सर्वाः देवताः तोषयति हेतोः अध्ययनज्ञानस्य नाम अर्थज्ञानस्य ईदृशं फलं तत्र अर्थज्ञानं न केवलम् अध्ययनमिति न चैतद् अध्ययनस्य फलमिति शङ्कनीयं विद्वांसमित्याम्ना दत्वा वेदं विद्वांसम् इति वेदं यो वेत्ति जानाति इत्युक्तत्वात् अर्थज्ञानस्य यदि अध्ययनमात्रस्य इयं स्तुतिः इति चेत् अन्यथा वेदमधीयानमित्याम्नायेत अतः वेदं विद्वांसमिति पदश्रवणात् अर्थज्ञानस्यैव इयं प्रशंसा अस्ति तस्मात् सर्वदेवता बुद्ध्या प्राणिभिः पूज्यस्य वेदार्थविदः लोकद्वयेऽपि श्रेयः प्राप्तिः उपपद्यते इति तैत्तिरीय ब्राह्मणगत मंत्रस्य अर्थः यदधीतम् अविज्ञातम् इत्यर्थस्य स्थाणुरयम् इत्यस्य च श्लोकस्य अर्थः अग्रे वर्ण्यते एतत् तुल्यः तथापि कालाधिक्यात् अत्र विरमामि अग्रे श्वः वयं तेषाम् अर्थानां चिन्तयिता स्मः यस्य निश्वसितं वेदाः यो वेदेभ्यो किलं जगत् निर्ममे तमहं वन्दे विद्यातीर्थ महेश्वर स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः रामकृष्णाय ते नमः।